ध्रुवासो अस्य कीकयोजनासः पुरक्षिदिगुं सुजनिमाजगाय तृप्त्येवः पृथिवीमेषयेताम् विचक्रमे सदच्च सम्महित्वा प्रविष्णुरस्तु तपतस्तवीयान् द्वेषकृत्यस्य स्तविरस्य नाम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वाम् अद्यतिष्ठद्दशाङ्कुलम् पुरुष एवेत पुंसर्वम् यद्भूतं यश्च भव्यम् उदारुदत्वस्येषाः यतन्नेनातिरोहति एतावानस्य महिमा अतो ध्यायाकुश्च पूरुषः पादोऽस्य विश्वभूतानि कृपा तस्यामृतं दिवि कृपाधूर्धवुते पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यग्रावते शासनानसने अभि तस्मात् यज्ञात् सर्वहुतः संवृतं वृषधाज्यं पशुगुस्तागुश्च